तुलस्यैप्रणयामित्वां सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यैप्रणयामित्वां सदा नन्दमयि प्रियः धूपदीपादिकं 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 सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यैप्रणयामित्वां सदा नन्दमयि प्रियः
धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः
धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः
धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः
धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः धूपदीपादिकं सर्वं सङ्गं सौवर्णगन्धकम् तुलस्यै प्रणयामि त्वां सदा नन्दमयि प्रियः